नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् पञ्चचत्वारिंशत् सर्गः। सीतापारुष्यम्। आर्तस्वरं तु तं भर्तुः विज्ञाय सदृशं वने उवाच लक्ष्मणं सीता गच्छ जानीहि राघवम् न हि मे हृदयं स्थाने जीवितं वावतिष्ठते क्रोशतः परमार्थस्य श्रुतशब्दो मया भृशम् आक्रन्दमानं तु वने भ्रातरं त्रातुमर्हसि तं क्षिप्रमभिधावध्वं भ्रातरं शरणैषिणं रक्षसां वशमापन्नं सिंहानामिव गोवृषं न जगाम ततोक्तस्तु भ्रातुराज्ञाय शासनं तमुवाच ततस्तत्र कुपिता जनकात्मजा सौमित्रे मित्ररूपेण भ्रातुस्त्वमसि शत्रुवत् यस्त्वमस्यामवस्थायां भ्रातरं नाभिपक्ष्यसे इच्छसि त्वं विनश्यन्तं रामं लक्ष्मणमत्कृते लोभान् मम कृते नूनं नानुगच्छसि राघवं व्यसनं ते प्रियं मन्ये स्नेहो भ्रातरिणास्ति ते तेन तिष्ठसि विस्रब्धः तमपश्यन् महाद्युतिं किं हि संशयमापन्ने तस्मिन्निह मया भवेन् कर्तव्यमिह तिष्ठन्त्यां यत्प्रधानस्त्वमागतः इति ब्रुवाणं वैदेहीं बाष्पशोकपरिप्लुताम् अब्रवील्लक्ष्मणस्त्रस्तां सीतामृगवधूमिव पन्नगासुरगन्धर्व देवमानुषराक्षसैः अशक्यस्तव वैदेही भर्ता जेतुं न संशयः देवी देवमनुष्येषु गन्धर्वेषु पतत्रिषु राक्षसेषु पिशाचेषु किन्नरेषु मृगेषु च दानवेषु च घोरेषु न स विद्येत शोभने यो रामं प्रतियुध्येत समरे वासवोपमम् अवद्य समरे रामः नैवं त्वं वक्तुमर्हसि न त्वामस्मिन् वने हातुम् उत्सहे राघवं विना अनिवार्यं बलं तस्य बलैर्बलवतामपि त्रिभिर्लोकैः समुद्युक्तैः शेश्वरैरपि सामरैः हृदयं निर्वृतं तेस्तु सन्तापस्त्यज्यतामयम् आगमिष्यति ते भर्ता शीघ्रं हत्वा मृगोत्तमं न च तस्य स्वरो व्यक्तं मायया केनचित् कृतः गन्धर्वनगरप्रज्ञां माया सा तस्य रक्षसः न्यासभूतासि वैदेही न्यस्ता मयि महात्मना रामेण त्वं वरारोहे न त्वां त्यक्तुमिकोत्सहे कृतवैराश्च कल्याणि वयमेतैर्निशाचरैः करस्य निधनादेव जनस्थानवदं प्रति राक्षसा विविधा वाचः विसृजन्ति महावने हिंसाविहारा वैदेही न चिन्तयितुमर्हसि लक्ष्मणेनैव मुक्ता सा क्रुद्धा संरक्तलोचना अब्रवीत् परुषं वाक्यं लक्ष्मणं सत्यवादिनम् अनार्या करुणारम्भ नृशंसकुलपांसन अहं तव प्रियं मन्ये रामस्य व्यसनं महद् रामस्य व्यसनं दृष्ट्वा तेनैतानि प्रभाषसे नैतच्चित्रं सपत्नेषु पापं लक्ष्मण यद्भवेन् त्वद्विदेषु नृशंसेषु नित्यं प्रच्छन्नचारिषु सुदुष्टस्त्वं वने रामम् एकमेकोऽनुगच्छसि मम हेतो प्रतिच्छन्नः प्रयुक्तो भरतेन वा तन्न सिद्ध्यति सौमित्रे तव वा भरतस्य वा कथमिन्दीवरश्यामं
पद्मपत्रनिपेक्षणम् उपसंश्रित्य भर्तारं कामयेयं पृथग्जनं समक्षं तव सौमित्रे प्राणांस्त्यक्षेण संशयः रामं विना क्षणमपि न हि जीवामि भूतले इत्युक्तपरुषं वाक्यं सीतया रोमहर्षणम् अब्रवील्लक्ष्मणः सीतां प्राञ्जलिर्विजितेन्द्रियः उत्तरं नोत्सहे वक्तुं दैवतं भवति मम वाक्यमप्रतिरूपं तु न चित्रं स्त्रीषु मैथिली स्वभावस्त्वेष नारीणाम् एवं लोकेषु दृश्यते विमुक्तधर्माच्च फलाः तीक्ष्णाभेदकरा स्त्रियः न सखे हीदृशं वाक्यं वैदेही जनकात्मजे श्रोत्रयोरुभयोर्मेद्य तप्तनाराचसन्निभम् उपशृण्वन्तु मे सर्वे साक्षिभूता वनेचराः न्यायवादीयता न्यायम् उक्तोऽहं परुषं त्वया दिक्त्वा मध्य प्रणश्यत्वं यन्मामेवं विशङ्कसे स्त्रीत्वा दुष्टस्वभावेन गुरुवाक्ये व्यवस्थितं गमिष्ये यत्र काकुत्स्थः स्वस्तितेस्तु वरानने रक्षन्तु त्वां विशालाक्षि समग्रावनदेवताः निमित्तानि हि घोराणि यानि प्रादुर्भवन्ति मे अपि त्वां सह रामेण पश्येयं पुनरागतः लक्ष्मणेनैव मुक्ता सा रुदन्ती जनकात्मजां प्रत्युवाच ततो वाक्यं तीव्रं बाष्पपरिप्लुता गोदावरीं प्रवेक्ष्यामि विना रामेण लक्ष्मण आबन्धिष्येत वा त्यक्ष्ये विषमे देहमात्मनः पिबाम्यहं विषं तीक्ष्णं प्रवेक्ष्यामि हुताशनं न त्वहं राघवादन्यं पदाभि पुरुषं स्पृशे इति लक्ष्मणमाकृष्य सीता दुःखसमन्वितां पाणिभ्यां रुदती दुःखाद् उदरं प्रजगानः तामर्थरूपां विमना रुदन्तीं सौमित्रिरालोक्य विशालनेत्राम् आश्वासयामास न चैव भर्तुः तं भ्रातरं किञ्चिदुवाच सीतां ततस्तु सीतामभिवाद्य लक्ष्मणः कृताञ्जलिः किञ्चिदपि प्रणम्य च अन्वीक्षमाणो बहुशश्च मैथिलीं जगाम रामस्य समीपमात्मवान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे सीतापारुष्यं नाम पञ्चचत्वारिंशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।